रोजमानस्य गुप्तपालगोत्रोद्भवस्य विगतानामदेवत्याः क्षेमस्थैर्यधैर्यविजयाभायोरोग्यैश्वर्याभि मनामञ्चाष्टकाम्याध्यफलसिद्ध्यर्थं शीघ्रमेव सत्वर उन्नतविवाहयोग्यताफलसिद्ध्यर्थं सङ्कल्पितघोर मनाभीष्टाफलसिद्ध्यर्थं यथाशक्ति एकादशरुद्रवाराभिषेकाञ्च करिष्ये अष्टरोजमानस्य गुप्तपालगोत्रोद्भवस्य धन्यवादनामदेस्य सुनीतनामदेवत्याक्षेमस्थैर्यधैर्यविजयाभायोरोग्यैश्वर्याभि मनामञ्चाष्टकाम्याध्यफलसिद्ध्यर्थं कञ्चनगोत्रोद्भवस्य पूर्णचन्द्रनामदेस्य लक्ष्मीप्रकाशनामदेवत्याः चन्द्रवरगोत्रोद्भवस्य जनहनुमन्तनामदेस्य विजयलक्ष्मीनामदेवत्याः मकरगोत्रस्य अप्पारवनामदेस्य स्वयंवरनामदेवत्याः अक्ष्वागोत्रस्य रविकुमारनामदेस्य सुरागनामदेवत्याः चक्रेरगोत्रस्य सङ्गयनामदेस्य शान्तनामदेवत्याः वरगोत्रस्य कृष्णारविनामदेस्य पद्मावतीनामदेवत्याः आर्यवरगोत्रस्य कलेश्वररावनामदेस्य लक्ष्मीनामदेवत्याः जनगोत्रस्य यशवन्तनामदेस्य षण्मुखसुन्दरनामदेवत्याः वत्सलगोत्रस्य श्यामशबरनामदेस्य नागवाणीनामदेवत्याः वल्लभगोत्रस्य वृषादनामदेस्य नागभन्नामदेवत्याः वैनोलगोत्रस्य सत्यनारायणनामदेस्य चिदानामदेवत्याः विभजगोत्रस्य नरेन्द्रनामदेस्य सीतामहालक्ष्मीनामदेवत्याः कन्नगोत्रस्य वेङ्कटेश्वरनामदेस्य रामलक्ष्मणामदेवत्याः रामकृष्णनामदेस्य रागिणीनामदेवत्याः पैडबालगोत्रस्य सीतारामयनामदेस्य सत्यवतनामदेवत्याः रामकृष्णनामदेस्य नागभन्नामदेवत्याः वल्लभगोत्रस्य वेदैकनामदेस्य राणीनामदेवत्याः कोणारगोत्रोद्भवस्य शङ्करनामदेस्य शङ्करनामदेस्य तिरुमलगोत्रस्य सुपालनामदेस्य वन्देश्वरीनामदेवत्याः नरेन्द्रगोत्रस्य वेङ्कटकृष्णारण्यनामदेस्य वरदाक्षीनामदेवत्याः रेखलगोत्रस्य वेङ्कटसतीर्नामदेस्य पावनीनामदेवत्याः कमलगोत्रस्य रामबाबुनामदेस्य कृष्णकुमारनामदेवत्याः पशुपालगोत्रस्य वेङ्कटेश्वरनामदेस्य बसवन्ननामदेवत्याः अङ्गेयनामदेस्य गौतमीनामदेवत्याः श्रोयमानस्य कौण्डिन्यमहर्गोत्रस्य अङ्गेयनामदेस्य कृष्णवीरनामदेवत्याः शनिर्गोत्रस्य नागराजनामदेस्य लक्ष्मीराजनामदेवत्याः हरिवरगोत्रस्य वीरयनामदेस्य तुलसीनामदेवत्याः मण्डलगोत्रस्य शनसर्वेश्वरनामदेस्य सीतानामदेवत्याः नागेन्द्रनामदेस्य राधानामदेवत्याः वलवलगोत्रस्य गोपयनामदेस्य रमणनामदेवत्याः मर्यादगोत्रस्य सुबलक्ष्मीनामदेवत्याः करुणाकरनामदेस्य ममतानामदेवत्याः सरोजमानस्य भोगनगोत्रस्य केशवनामदेस्य केशवनामदेस्य देवीनामदेवत्याः वामनगोत्रस्य वेङ्कटनामदेस्य श्रीलक्ष्मीनामदेवत्याः गंगाधरगोत्रस्य प्रसादनामदेस्य पद्मानामदेवत्याः दभवरगोत्रस्य श्रीनिवासरावनामदेस्य नागेश्वरनामदेवत्याः कमलगोत्रस्य श्रीरोनामदेस्य तिरुपतम्मनामदेवत्याः मार्कण्डेयगोत्रस्य नागेश्वररावनामदेस्य अनुषानामदेवत्याः कमलनामदेवस्य वेङ्कटेश्वरनामदेस्य अन्यनामदेवत्याः साकुटुम्बानामश्रोयमानश्रेष्ठगोत्रस्य सत्यनारायणनामदेस्य राणीनामदेवत्याः बलगोत्रस्य गान्धर्वानामदेस्य दत्तानामदेवत्याः परिवारगोत्रस्य प्रलाभनामदेस्य गणपत्याः कुमारीनामदेवत्याः विजयगोत्रस्य पिचरनामदेस्य लक्ष्मीनामदेवत्याः विजयबालगोत्रस्य मल्लिकार्जुननामदेस्य रामदेवनामदेवत्याः जगन्नाथगोत्रस्य साईबाबानामदेस्य रुक्मिणीनामदेवत्याः इंद्रगोत्रस्य सत्यनारायणनामदेस्य प्रभेरनामदेवत्याः मधुरगोत्रस्य राधम्मनामदेवत्याः तिरुवदलनामदेस्य अनुषानामदेवत्याः कुट्नागोत्रस्य मण्डारिनामदेस्य अरुणानामदेवत्याः नवलगोत्रस्य कोटिनामदेस्य राधम्मनामदेवत्याः जलदेवगोत्रस्य श्रीनिवासरावनामदेस्य पल्लवीनामदेवत्याः कमलनामगोत्रस्य कृष्णनामदेस्य जानकीदेवीनामदेवत्याः कमलनामगोत्रस्य वेङ्कटेश्वरनामदेस्य लक्ष्मीनामदेवत्याः नवलगोत्रस्य वेङ्कटेश्वरनामदेस्य ललितानामदेवत्याः माधवगोत्रस्य वेङ्कटेश्वरनामदेस्य मलिकनामदेवत्याः कुमारगोत्रस्य नवलनामदेस्य आनन्दनामदेवत्याः रामकुमारः वीरचारगोत्रस्य रमणीनामदेस्य राधानामदेवत्याः मनोगोत्रस्य आदिनामदेवत्याः वेङ्कटेश्वरनामदेस्य पुण्यारूनामदेवत्याः अष्टरोजमानस्य पिडबालगोत्रस्य राजेश्वरीनामदेवत्याः माहेश्वररावनामदेस्य सुरागोत्रस्य श्रीनिवासरावनामदेस्य चित्तमनामदेवत्याः कनकाचार्यगोत्रस्य विनयकुमारनामदेस्य सुधारनामदेवत्याः वेन्द्रगोत्रस्य नागेश्वररावनामदेस्य भद्रमनामदेवत्याः वृषभगोत्रस्य रविप्रसादनामदेस्य सैकवाणीनामदेवत्याः कमलनामगोत्रस्य श्रीनिवासरावनामदेस्य वालेश्वरीनामदेवत्याः धनगोत्रस्य आदिलक्ष्मीनामदेवत्याः ऋतुमहारावनामदेस्य जगन्नाथगोत्रस्य सुब्बारावनामदेस्य वाणीनामदेवत्याः चित्रगोत्रस्य रमेशनामदेस्य हेमानामदेवत्याः मुद्रगोत्रस्य वेङ्कटेश्वरनामदेस्य पुष्पावतीनामदेवत्याः ताळिगोत्रस्य चन्द्रनामदेस्य लक्ष्मीनामदेवत्याः सुवर्णगोत्रस्य सञ्जीवनामदेस्य ज्योतिनामदेवत्याः धनगोत्रस्य कृष्णानामदेस्य लक्ष्मीनामदेवत्याः चिन्नगोत्रस्य वेङ्कटेश्वरनामदेस्य कवितानामदेवत्याः मुद्रगोत्रस्य वेङ्कटवरप्रसादनामदेस्य विशाखानामदेवत्याः कवितागोत्रस्य
ఏడు కొండల నామధేశ్య లక్ష్మీ నామదేవత్యాజ వృందానం अलकटवत्रस्य नामधेयस्य सीतानामधेयस्य पुलोटवत्रस्य रामनामधेयस्य कृष्णकुमारनामधेयस्य पुट्टमवत्रस्य सीतानामधेयस्य नागेन्द्रनामधेयस्य कपालवत्रस्य कृष्णारामनामधेयस्य श्रीबलनामधेयस्य दामालवत्रस्य रामालनामधेयस्य सुजातनामधेयस्य पुलोटवत्रस्य वडेश्वरनामधेयस्य नागदेवनामधेयस्य चिन्नवत्रस्य गुरुप्रसादनामधेयस्य राज्यलक्ष्मीनामधेयस्य नाभिलवत्रस्य प्रभाकरनामधेयस्य विजयलक्ष्मीनामधेयस्य रावणपालः अष्टरोजमानोजमानस्य कोटबलवत्रस्य वेंकटेश्वरनामधेयस्य श्री सरज्योतिनामधेयस्य कोटिनिर्वत्रस्य जानारिनामधेयस्य आदिलक्ष्मीनामधेयस्य पार्वतीनामधेयस्य चंद्रानायकनामधेयस्य ज्वालीबाईनामधेयस्य पुलोटभद्रस्य वेंकटेश्वरनामधेयस्य दलदानामधेयस्य मुल्लोटभद्रस्य नामवडेश्वरनामधेयस्य कवितानामधेयस्य कपालवत्रस्य सत्यनारायणनामधेयस्य वाणीश्रीनामधेयस्य मुल्लोटभद्रस्य अर्षवर्धननामधेयस्य त्रिव्यानामधेयस्य कडिवालवत्रस्य प्रवीणकुमारनामधेयस्य सूर्यकान्तनामधेयस्य अश्वराजमानस्य नवलवत्रस्य वेंकटेश्वरनामधेयस्य पार्वतीनामधेयस्य नामलवत्रस्य नागेन्द्रनामधेयस्य अभिराजनामधेयस्य नवेन्द्रनामधेयस्य मुद्रावत्रस्य वाक्यलक्ष्मीनामधेयस्य वेंकटेश्वरनामधेयस्य राजराजनरेन्द्रवत्रस्य रामानुजनामधेयस्य रामनामधेयस्य कनकवत्रस्य वेंकटेश्वरनामधेयस्य सुरेन्द्रनामधेयस्य वेंकटवत्रस्य वेंकटनामधेयस्य पद्मनाभदेवत्या देवदत्तस्य वेंकटेश्वरनामधेयस्य मूलमनामधेयस्य कुमार अष्टभुजमानस्य कमलवाणवत्रस्य कृष्णनामधेयस्य भाग्यमनामधेयस्य वेणुवत्रस्य रमणारनामधेयस्य सुशेरनामधेयस्य मुद्रावत्रस्य अन्तरावरनामधेयस्य रमादेवनामधेयस्य जगवत्रस्य रामनामधेयस्य नागलक्ष्मीनामधेयस्य कमलवत्रस्य वेंकटरविकुमारनामधेयस्य लक्ष्मीनामधेयस्य नकुलवत्रस्य वेंकटनामधेयस्य राजलक्ष्मीनामधेयस्य तिरुवत्रस्य कृष्णप्रसादनामधेयस्य विजयलक्ष्मीनामधेयस्य देववत्रस्य नागेनामधेयस्य रामान्यनामधेयस्य चन्द्रवत्रस्य गोपीकृष्णनामधेयस्य नागकन्यानामधेयस्य ताडिबलवत्रस्य रामनामधेयस्य रमणानामधेयस्य बलवत्रस्य रामारामनामधेयस्य संयुक्तनामधेयस्य गन्धर्वत्रस्य कृष्णाञ्जलनामधेयस्य राजेश्वरीनामधेयस्य बैडबालवत्रस्य नरसिंहनामधेयस्य चन्द्रकलानामधेयस्य बैडबालवत्रस्य श्रीनिवासनामधेयस्य रमादेवनामधेयस्य सनातनवत्रस्य सुपारावनामधेयस्य कृष्णमाचार्यनामधेयस्य रमादेवनामधेयस्य कनकवरवत्रस्य वेंकटेश्वरनामधेयस्य नागेश्वरनामधेयस्य बैडबालवत्रस्य कोटीश्वरनामधेयस्य देवप्रकाशनामधेयस्य हरिनामधेयस्य सर्वब्रह्मानामश्वरोजमानस्य रूपलवत्रस्य सांबशिवनामधेयस्य सरोजनामधेयस्य अनिमलवत्रस्य वेंकटेश्वरनामधेयस्य मंगलनामधेयस्य मधुरवत्रस्य चैतन्यनामधेयस्य नागकृष्णनामधेयस्य काश्यपवत्रस्य मोहननामधेयस्य नागलक्ष्मीनामधेयस्य कोटिनवत्रस्य मोहननामधेयस्य पद्मावतीनामधेयस्य तिरुवत्रस्य लक्ष्मीनामधेयस्य लक्ष्मीनामधेयस्य पराशरवत्रस्य विजयनामधेयस्य सत्यवदनामधेयस्य प्रथमवत्रस्य वेंकटकुमारनामधेयस्य प्रबलनामधेयस्य लोकेश्वराजनामधेयस्य अम्बलवत्रस्य रमानामधेयस्य राकेशनामधेयस्य रुणादिव्यानामधेयस्य कुलवत्रस्य नागेश्वरनामधेयस्य साम्राज्यनामधेयस्य पेलवालवत्रस्य लक्ष्मणनामधेयस्य हिलवालनामधेयस्य रमादेवनामधेयस्य मुनिलवत्रस्य अंजनामधेयस्य वैकृष्णनामधेयस्य वेंकटेश्वरीनामधेयस्य कनकवरवत्रस्य वेंकटकृष्णनामधेयस्य श्रावणीनामधेयस्य वेंकटवत्रस्य हिलवालनामधेयस्य वेंकटरामनामधेयस्य माधववत्रस्य रामान्यनामधेयस्य लक्ष्मीप्रदनामधेयस्य मालवत्रस्य हिलवालनामधेयस्य रोजनामधेयस्य पौत्रवत्रस्य वेंकटवालनामधेयस्य सुजातनामधेयस्य गंगाधरवत्रस्य वेंकटेश्वरनामधेयस्य वेंकटरमणनामधेयस्य अष्टरोजमानस्य पार्वतस्य मुरलीकृष्णनामधेयस्य दुर्गानामधेयस्य बैडबलवत्रस्य ऋतुभरनामधेयस्य विजयलक्ष्मीनामधेयस्य बैडबलवत्रस्य नागेश्वरनामधेयस्य वेरमनामधेयस्य मणिभट्टवत्रस्य स्पन्दनामधेयस्य संज्ञानामधेयस्य ध्रुवनामधेयस्य मधुनवत्रस्य निलवालनामधेयस्य प्रवीरनामधेयस्य गौणवत्रस्य नागेश्वरनामधेयस्य कृष्णचैतन्यनामधेयस्य निलवत्रस्य कृष्णानामधेयस्य सरस्वतीनामधेयस्य अस्त्रोजमानस्य रजलवत्रस्य कृष्णानामधेयस्य भट्टावतीनामधेयस्य बैडबालवत्रस्य शिवशङ्करनामधेयस्य योगारावनामधेयस्य लक्ष्मीनामधेयस्य निलवत्रस्य चिरञ्जयनामधेयस्य नागमनामधेयस्य माधववत्रस्य गोपीकुमारनामधेयस्य नव्यकृष्णकुमारनामधेयस्य माधववत्रस्य किशोरकुमारनामधेयस्य लक्ष्मीदत्तनामधेयस्य माधववत्रस्य सुपारवनामधेयस्य कृष्णकुमारनामधेयस्य रमणवत्रस्य जवयनामधेयस्य आंजनेयनामधेयस्य सावित्रीनामधेयस्य जगन्नाथवत्रस्य अनुराधनामधेयस्य शान्तकुमारनामधेयस्य असुरोजमानस्य गंगाधरवत्रस्य पिच्चयभक्तांजनेयनामधेयस्य वेंकटनाथनामधेयस्य गमनवत्रस्य नागाच्युतनामधेयस्य अंजयनामधेयस्य कुमारनामधेयस्य नारायणवत्रस्य रामकृष्णनामधेयस्य भाग्यलक्ष्मीनामधेयस्य वरदवत्रस्य कृष्णनामधेयस्य कृष्णनामधेयस्य गोवर्धननामधेयस्य कृष्णकुमारनामधेयस्य जगन्नाथवत्रस्य राधानामधेयस्य रुक्मिणीनामधेयस्य
अभोनकपत्रस्य वेङ्कटेश्वरनामधेयस्य कुमारनामधेयस्य भद्रदत्तपत्रस्य शङ्कराचार्यनामधेयस्य नागलक्ष्मीनामधेयस्य अष्टभुजवारस्य दिव्यपत्रस्य जगवस्त्रनामधेयस्य कोटेश्वरीनामधेयस्य मौञ्जपत्रस्य जगवस्त्रनामधेयस्य राजलक्ष्मीनामधेयस्य विपालपत्रस्य सत्यनारायणनामधेयस्य विजयलक्ष्मीनामधेयस्य ऐनपत्रस्य वेङ्कटेश्वरनामधेयस्य कुमारनामधेयस्य मौनिकानामधेयस्य अश्विनोजमानस्य विपलपत्रस्य बाहुलज्जयनामधेयस्य लतानामधेयस्य उडुपलपत्रस्य श्रीनिवासनामधेयस्य श्रीन्द्रनामधेयस्य क्षत्रपत्रस्य नागेश्वरनामधेयस्य नागरनामधेयस्य विपलपत्रस्य सूर्यनागेश्वरनामधेयस्य सुरेन्द्रनामधेयस्य दुर्गोत्रस्य कुमारनामधेयस्य काव्यनामधेयस्य मित्रपत्रस्य वरुणेश्वरनामधेयस्य देशनामधेयस्य कौरजपत्रस्य यशवन्तनामधेयस्य नाग यशवन्तनामधेयस्य कौशल्यामधेयस्य भट्टपत्रस्य वरुणेन्द्रनामधेयस्य लक्ष्मीनामधेयस्य रघुपत्रस्य कृष्णानामधेयस्य लक्ष्मीप्रधाननामधेयस्य विलोकपत्रस्य जयवासनामधेयस्य इन्द्राज्योतिनामधेयस्य विलोकपत्रस्य वेङ्कटेश्वरनामधेयस्य भवतन्द्रनामधेयस्य राजेश्वरीनामधेयस्य अस्त्रोजमानस्य नाभिलोकपत्रस्य रमेशनामधेयस्य मञ्जुनामधेयस्य कन्यापत्रस्य राजेश्वरनामधेयस्य पद्मावतीनामधेयस्य नागमहेन्द्रपत्रस्य दुर्गैनामधेयस्य पिच्छमनामधेयस्य पुराणपत्रस्य रामारामनामधेयस्य लक्ष्मीनामधेयस्य उपालपत्रस्य रथाकुमारनामधेयस्य जगरामकृष्णनामधेयस्य नरेन्द्रनामधेयस्य जयपालपत्रस्य सीतारामनामधेयस्य नीलमानामधेयस्य परिपालपत्रस्य वेङ्कटेश्वरनामधेयस्य सुब्रह्मनामधेयस्य जयपौरपत्रस्य वेङ्कटकृष्णनामधेयस्य श्रावणीनामधेयस्य जयपौरपत्रस्य नागकृष्णनामधेयस्य गोमनामधेयस्य चित्रवलपत्रस्य वेङ्कटनिवासनामधेयस्य लक्ष्मीवसुन्धरादेवनामधेयस्य उत्तरपत्रस्य दिनेशनामधेयस्य नागकृष्णनामधेयस्य उत्तरपत्रस्य रविनामधेयस्य लिङ्गमनामधेयस्य ग्रन्थपत्रस्य विष्णुप्रदातनामधेयस्य श्रीदेवीनामधेयस्य शिवपत्रस्य वेङ्कटेश्वरनामधेयस्य वेङ्कटसीतारामनामधेयस्य किताबस्पोत्रोद्भवस्य नागेन्द्रनामधेयस्य सुजातनामधेयस्य गौरकुमार पद्मनाभपत्रस्य वेङ्कटनामधेयस्य वाणीनामधेयस्य कमलपत्रस्य वेङ्कटेश्वरनामधेयस्य श्रीदेवीनामधेयस्य कटिवारपत्रस्य वेङ्कटेश्वरनामधेयस्य अरुणकुमारनामधेयस्य पामुलपत्रस्य वेङ्कटलक्ष्मीकुमारनामधेयस्य नैतिकनामधेयस्य लक्ष्मारेड्डिनामधेयस्य जलवेदपत्रस्य कृष्णारामनामधेयस्य पार्थेयनामधेयस्य कमलपत्रस्य नागेन्द्रनामधेयस्य भवानीनामधेयस्य नागेन्द्रपत्रस्य रामारामनामधेयस्य वीररामनामधेयस्य कमलपत्रस्य नागराजनामधेयस्य नागराणीनामधेयस्य सुन्द्रस्यपत्रस्य सुधाकरनामधेयस्य दुर्गनामधेयस्य ग्रन्थपत्रस्य निशान्तनामधेयस्य नरेशनामधेयस्य वेङ्कटपत्रस्य लक्ष्मीनामधेयस्य विनोदकुमारनामधेयस्य श्रीशनामधेयस्य नरपत्रस्य सत्यवतनामधेयस्य वेङ्कटेश्वरनामधेयस्य श्रीशनामधेयस्य वेङ्कटपत्रस्य जयवासनामधेयस्य इन्द्रानामधेयस्य आर्यपत्रस्य यलमन्देनामधेयस्य वेङ्कटनामधेयस्य परिपालपत्रस्य रामानामधेयस्य पद्मावतीनामधेयस्य काकुटुम्बानाम् अष्टभुजमानस्य दशरथपत्रस्य पुष्पलालनामधेयस्य श्रावणीनामधेयस्य भद्रदत्तपत्रस्य वेङ्कटलक्ष्मणाचार्यनामधेयस्य सरितानामधेयस्य मुद्रापत्रस्य लक्ष्मीनरसिंहनामधेयस्य वरलक्ष्मीनामधेयस्य काकलपत्रस्य श्रीवासनामधेयस्य वाणीनामधेयस्य जगदेवपत्रस्य कृष्णारेड्डिनामधेयस्य भारतमनामधेयस्य कुलपत्रस्य वेङ्कटेश्वरनामधेयस्य शुभमनामधेयस्य दुर्गपत्रस्य महेश्वरनामधेयस्य सुभद्रानामधेयस्य जयपत्रस्य नागकृष्णनामधेयस्य वेङ्कटनामधेयस्य रघुभाग्यपत्रस्य सत्यनारायणराजनामधेयस्य सुशेषनामधेयस्य कमलपत्रस्य कृष्णमाचार्यनामधेयस्य कल्याणगोपीनामधेयस्य रमादेवीनामधेयस्य पौरवपत्रस्य प्रदातनामधेयस्य लक्ष्मीनामधेयस्य दुर्गपत्रस्य बाबूनामधेयस्य नागवन्नामधेयस्य प्रकटचक्रपत्रस्य राजेश्वरनामधेयस्य रमादेवीनामधेयस्य येरुवाकुपत्रस्य वेङ्कटरेड्डिनामधेयस्य स्वातीनामधेयस्य येरुपत्रस्य नागरेड्डिनामधेयस्य कृष्णवीरनामधेयस्य यजपालपत्रस्य वजुरेड्डिनामधेयस्य लक्ष्मीनामधेयस्य श्रीपालपत्रस्य सत्यवीरवेङ्कटनामधेयस्य लीलानामधेयस्य काकुटुम्बानाम् कमलपत्रस्य श्रीनिवासनामधेयस्य कुलम्बनामधेयस्य परिपालपत्रस्य भास्करनामधेयस्य शङ्करनामधेयस्य गङ्गापत्रस्य रामकृष्णनामधेयस्य प्रवीरनामधेयस्य काशीविश्वनाथपत्रस्य रामाचार्यनामधेयस्य पुरवेन्द्रपत्रस्य कृष्णनामधेयस्य लक्ष्मीनामधेयस्य किनीरपत्रस्य धृतनामधेयस्य कुमारनामधेयस्य कमलपत्रस्य धृतनामधेयस्य नागलक्ष्मीनामधेयस्य पुट्टापत्रस्य श्रीनिवासनामधेयस्य धनलक्ष्मीनामधेयस्य वरलक्ष्मीपत्रस्य विष्णुवर्धननामधेयस्य सीतामहालक्ष्मीनामधेयस्य कमलपत्रस्य रणजितनामधेयस्य सीतमनामधेयस्य कमलपत्रस्य कृष्णनामधेयस्य रामराज्यनामधेयस्य कमलपत्रस्य रामहेश्वरनामधेयस्य जयश्रीनामधेयस्य रञ्जयनामधेयस्य सैजनामधेयस्य इंद्रपत्रस्य राजेश्वरनामधेयस्य रामनामधेयस्य पौरपत्रस्य नारायण सत्यनारायणनामधेयस्य लक्ष्मीनामधेयस्य परिपालपत्रस्य सत्यनारायणनामधेयस्य सुजातनामधेयस्य कमलपत्रस्य वेङ्कटनारायणनामधेयस्य अंजनामधेयस्य काकुटुम्बानाम् अष्टभुजमानस्य परिपालपत्रस्य रामानामधेयस्य
वेंकटरमणावदेवत्या गुणवत्तस्य रमेशनामधेयस्य सुजातनामधेयत्या कमलवत्तस्य हरिकृष्णनामधेयस्य सुजातनामधेयत्याः तजनवत्तस्य गोवर्धनामधेयस्य भार्गवीनामधेयत्या नकलवत्तस्य गोवर्धननामधेयस्य गोविन्दनामधेयत्या कमलवत्तस्य गोविन्दनामधेयस्य रजनीनामधेयत्या कमलवत्तस्य जयदक्षिणामधेयत्या दुर्गजनामधेयस्य लक्ष्मीनामधेयत्या मृगवत्तस्य मुक्तैवामनामधेयस्य श्रीशुकुमारनामधेयत्या भोगवत्तस्य समर्पदानामधेयस्य वेंकटानामधेयस्य लक्ष्मीकुमारनामधेयत्या कमलवत्तस्य वेंकटेश्वरनामधेयस्य कुलमनामधेयत्या मानामधेयत्या जगदीशनामधेयस्य विजयलक्ष्मीनामधेयत्या चंद्रवत्तस्य संदीपकुमारनामधेयस्य सुजयनामधेयत्या नारायणवत्तस्य आञ्जनेयनामधेयस्य वसन्तनामधेयत्या कमलवत्तस्य उद्धवनामधेयस्य कामिनीनामधेयत्या जनेयवत्तस्य उदयनामधेयस्य हरिवेरनामधेयत्या अश्रोजमानस्य उदयवत्तस्य कोटिनामधेयस्य वाणीनामधेयत्या कवणितवत्तस्य वेंकटेश्वरनामधेयस्य वेंकटसत्यमणिनामधेयत्या कवण्यमहामवत्तस्य जयप्रदानामधेयस्य लक्ष्मीनामधेयत्या सार्वब्रह्मानामश्रोजमानस्य जयप्रदवत्तस्य आञ्जनेयनामधेयस्य राधमनामधेयत्या जयप्रदवत्तस्य भरराजनामधेयस्य तुलमनामधेयत्या व्यापारवत्तस्य युगनामधेयस्य भगवादीनामधेयत्या पतुलवत्तस्य चन्द्रजगन्नामधेयस्य लक्ष्मीनामधेयत्या नारलवत्तस्य वेंकटनामधेयस्य वेंकटरमणनामधेयत्या माधवीवत्तस्य रामकृष्णनामधेयस्य नागनामधेयत्या कोणालवत्तस्य रामकोटनामधेयस्य माधवीनामधेयत्या कमलवत्तस्य अनन्तरामधेयस्य वीणानामधेयत्या दावडम्बाला कोटवत्तस्य कृष्णानामधेयस्य नागनामधेयत्या नकुलवत्तस्य वेंकटेश्वरनामधेयस्य विजयलक्ष्मीनामधेयत्या मणिवत्तस्य वेंकटेश्वरनामधेयस्य चित्तमनामधेयत्या लोचनामधेयस्य रमेशनामधेयस्य महादेवनामधेयत्या जगन्नाथस्य तिरुपतिनामधेयस्य लक्ष्मीनामधेयत्या यमन्द्रवत्तस्य जगन्नाथस्य वारानामधेयत्या सोलावत्तस्य कृष्णानामधेयस्य सीतामहालक्ष्मीनामधेयत्या कटिपालवत्तस्य लक्ष्मीनामधेयस्य सीतानामधेयत्या पदपलवत्तस्य राजेश्वरनामधेयस्य राजेश्वरीनामधेयत्या कटिपालवत्तस्य कीर्तिप्रियनामधेयत्या नागलवत्तस्य वेंकटेश्वरनामधेयस्य सौम्यनामधेयत्या सुब्रतवत्तस्य वेंकटाचलनामधेयस्य दुर्गावतीनामधेयत्या वंशवालवत्तस्य शेषाचार्यनामधेयस्य पद्मावतीनामधेयत्या येलवालवत्तस्य वेंकटनामधेयस्य ज्योतिनामधेयत्या कटिपालवत्तस्य सत्यनारायणनामधेयस्य सुजातनामधेयत्या मन्दारनामधेयस्य सीतामहालक्ष्मीनामधेयत्या सावडम्बानाम् अश्वरोजमानस्य कटिपालवत्तस्य वेंकटेशनामधेयस्य कल्याणीनामधेयत्या पुण्यरवत्तस्य राजदेवनामधेयस्य नमोजनामधेयत्या जनरवत्तस्य दुर्गानामधेयस्य लक्ष्मीनामधेयत्या जनरवत्तस्य वेंकटेश्वरनामधेयस्य राधानामधेयत्या मिथुनवत्तस्य वेंकटकृष्णप्रसादनामधेयस्य त्रिदेवीनामधेयत्या कमलवत्तस्य वेणुवामनामधेयस्य ध्रुववारदेनामधेयत्या वेणुवामवत्तस्य कृष्णनामधेयस्य माधवीनामधेयत्या अश्वरोजमानस्य वेंकटेश्वरनामधेयस्य कृष्णवीरनामधेयत्या दभवत्तस्य जगन्नाथनामधेयस्य सत्यवतीनामधेयत्या जयपुरवत्तस्य वेंकटेश्वरनामधेयस्य सत्यवतीनामधेयत्या तिरुपतिवत्तस्य वेंकटेश्वरनामधेयस्य विजयलक्ष्मीनामधेयत्या जनेयवत्तस्य रामकृष्णनामधेयस्य नागनामधेयत्या जनेयवत्तस्य हनुमन्तरावनामधेयस्य राणीनामधेयत्या रघुवत्तस्य नारायणनामधेयस्य राधमनामधेयत्या जयसुरजनवत्तस्य वेंकटेश्वरनामधेयस्य लीलावतीनामधेयत्या दावडम्बाला कुंचनामि भवनवत्तस्य उच्चैनामधेयस्य वेंकटरामनामधेयत्या कुलवत्तस्य किशोरकुमारनामधेयस्य चन्द्रानामधेयत्या ताडिपर्वतस्य वेणुगोपालनामधेयस्य सुधाकरनामधेयत्या कमलवत्तस्य आञ्जनेयनामधेयस्य मङ्गलनामधेयत्या कमलवत्तस्य गोपालकृष्णनामधेयस्य सिन्धूरानामधेयत्या कमलवत्तस्य जलवादनामधेयस्य पद्मावतीनामधेयत्या जनपालवत्तस्य वेदवरनामधेयस्य रत्तमनामधेयत्या दावडम्बाला देवसुरवत्तस्य माधवरायनामधेयस्य राजेश्वरीनामधेयत्या दावडम्बाला अश्वरोजमानस्य पुत्रवत्तस्य लक्ष्मीनामधेयस्य वेंकटरामनामधेयत्या मलयपुरवत्तस्य राजदेवनामधेयस्य अश्विनीनामधेयत्या जलवेणुवत्तस्य जलवादनामधेयस्य वाणीकरनामधेयत्या उल्लाटवत्तस्य जलवादनामधेयस्य विजयलक्ष्मीनामधेयत्या मध्यमण्डवत्तस्य जलवायुनामधेयस्य नन्दिनीनामधेयत्या उल्लाटवत्तस्य नागेश्वरनामधेयस्य अन्नपूर्णामधेयत्या कवणितवत्तस्य जलवादनामधेयस्य रमादेवीनामधेयत्या कमलवत्तस्य अनिलकुमारनामधेयस्य मणिकृष्णवीरनामधेयत्या मार्गपत्रोद्भवस्य सदाकृष्णनामधेयस्य गीतानामधेयत्या दावडम्बाला अश्वरोजमानस्य दशमवत्तस्य जनार्दनरेड्डिनामधेयस्य भद्रम्मनामधेयत्या मुखरणवत्तस्य गोविन्दरेड्डिनामधेयस्य सत्यवतीनामधेयत्या पुत्रनवत्तस्य मृगकृष्णनामधेयस्य रावणीनामधेयत्या सार्वब्रह्माणाम् अष्टरोजमानस्य अचलवत्तस्य नागेन्द्रराजनामधेयस्य वाणीनामधेयत्या जयपुरवत्तस्य तिरुमलनामधेयस्य लक्ष्मीनामधेयत्या विप्लवत्तस्य रामकृष्णनामधेयस्य नागनामधेयत्या भारद्वाजवत्तस्य आञ्जनेयनामधेयस्य भवानीनामधेयत्या कमलवत्तस्य वेंकटेश्वरनामधेयस्य तिरुपतिनामधेयत्या मधुरवत्तस्य जगन्नाथनामधेयस्य वेंकटनामधेयत्या
शिवगोत्रस्य रामनामधेयस्य अन्नपूर्णामधेयस्य श्रीमलगोत्रस्य जमनीनामधेयस्य दुर्गानामधेयस्य चित्रपटगोत्रस्य ऋतुमलनामधेयस्य कृष्णकुमारनामधेयस्य कमलगोत्रस्य वेङ्कटेश्वरनामधेयस्य जमनामधेयस्य कमलगोत्रस्य आञ्जनेयनामधेयस्य वेङ्कटेश्वरनामधेयस्य देवलक्ष्मीनामधेयस्य मन्मथगोत्रस्य वेङ्कटेश्वरनामधेयस्य रमादेवनामधेयस्य कलकटगोत्रस्य भोजनामधेयस्य रङ्गमनामधेयस्य रेणुवादिनामधेयस्य अरुणानामधेयस्य अष्टरोजमानस्य करेणगोत्रस्य त्रिहुलनामधेयस्य कवितानामधेयस्य मनोरगोत्रस्य वेङ्कटेश्वरनामधेयस्य तिरुवदमनामधेयस्य कमलगोत्रस्य हनुमन्तरावनामधेयस्य अञ्जनेयकुमारनामधेयस्य कमलगोत्रस्य लक्ष्मीनारायणनामधेयस्य नागरनामधेयस्य जागरणवार लोकगोत्रस्य रामानामधेयस्य वीरेन्द्रप्रसादनामधेयस्य सुरेन्द्रनामधेयस्य अग्निगोत्रस्य सिद्धार्थनामधेयस्य तेजस्वीनामधेयस्य अमृतगोत्रस्य राघवेन्द्रनामधेयस्य विजयलक्ष्मीनामधेयस्य मुट्टारवन्द्रस्य कृष्णार्जुनामधेयस्य वेङ्कटरमणामधेयस्य बल्लेलवरगोत्रस्य रमेशनामधेयस्य रमणामधेयस्य मकरगोत्रस्य सावित्रीनामधेयस्य राजदेवनामधेयस्य सुरेन्द्रनामधेयस्य वैवारगोत्रस्य गोपालनामधेयस्य त्रिदेवीनामधेयस्य विग्रहगोत्रस्य कोटेश्वरनामधेयस्य बालम्मनामधेयस्य कडिबलगोत्रस्य वेङ्कटबालनामधेयस्य कृष्णकुमारनामधेयस्य जनमन्त्रगोत्रस्य प्रीतिनामधेयस्य विशालकुमारनामधेयस्य लोकगोत्रस्य वेङ्कटेश्वरनामधेयस्य चायमनामधेयस्य कमलगोत्रस्य नामधेयस्य लक्ष्मीनामधेयस्य कमलगोत्रस्य कृष्णानामधेयस्य लक्ष्मीनामधेयस्य आर्यगोत्रस्य ओम हरिकृष्णनामधेयस्य विजयकुमारनामधेयस्य चण्डगोत्रस्य वेङ्कटकृष्णरावनामधेयस्य राधानामधेयस्य श्रीगणगोत्रस्य श्रीनिवासरावनामधेयस्य नीरजानामधेयस्य दावणबाल अष्टरोजमानस्य रेतगोत्रस्य रामबावनामधेयस्य श्रीकन्यानामधेयस्य पुनर्गोत्रस्य सोमयनामधेयस्य वेङ्कटमनामधेयस्य कटगोत्रस्य नागेश्वरनामधेयस्य पुरेश्वरीनामधेयस्य कटगोत्रस्य सीतारामनामधेयस्य श्रीनिवासरावनामधेयस्य कृष्णकुमारनामधेयस्य रविगोत्रस्य नामधेयस्य वसन्तनामधेयस्य पुनर्गोत्रस्य गुरुप्रसादनामधेयस्य प्रशान्तनामधेयस्य इंद्रगोत्रस्य केतवनामधेयस्य ज्योतिनामधेयस्य वीरेन्द्रगोत्रस्य रोजमानस्य मधुपालगोत्रस्य वेदामित्रनामधेयस्य कृष्णकुमारनामधेयस्य वीरभद्रगोत्रस्य वेङ्कटेश्वरनामधेयस्य सुशीलनामधेयस्य वीरभद्रगोत्रस्य नरसिंहनामधेयस्य राजराजेश्वरीनामधेयस्य भजनगोत्रस्य कोटेश्वरनामधेयस्य नागभूषणनामधेयस्य गान्धीनामधेयस्य कनकगोत्रस्य रामाञ्जनेयनामधेयस्य गोपीकुमारनामधेयस्य यदावरगोत्रस्य श्रीनिवासरावनामधेयस्य उषालनामधेयस्य विभागोत्रस्य मङ्गलयारनामधेयस्य पूर्णकुमारनामधेयस्य दुर्गाभवानामधेयस्य कनकगोत्रस्य मुत्तैनामधेयस्य ध्यानसेनानामधेयस्य आदाकुटुम्बाल येरुबागोत्रस्य वेङ्कटकृष्णानामधेयस्य लक्ष्मीनरसिंहनामधेयस्य कमलगोत्रस्य गोवर्धननामधेयस्य वेङ्कटविजयकुमारनामधेयस्य कनकगोत्रस्य श्रीनिवासरावनामधेयस्य रमादेवनामधेयस्य गुरुचरगोत्रस्य नगेशबाबुनामधेयस्य नागेश्वरीनामधेयस्य जयगुरुगोत्रस्य सावित्रीनामधेयस्य गोपालकृष्णनामधेयस्य कलिबालगोत्रस्य नागमल्लेश्वरनामधेयस्य राधानामधेयस्य गोत्रस्य आञ्जनेयनामधेयस्य वीरेनामधेयस्य भरतगोत्रस्य सत्यनारायणनामधेयस्य सौभाग्यवतनामधेयस्य कुमार इडबालगोत्रस्य किशोरनामधेयस्य लक्ष्मीनामधेयस्य कमलगोत्रस्य नारायणनामधेयस्य स्वातिनामधेयस्य कडिबलगोत्रस्य जमनीनामधेयस्य वीरम्मनामधेयस्य कल्याणगोत्रस्य सत्यनारायणनामधेयस्य सुजातनामधेयस्य वेङ्कटगोत्रस्य चारवनामधेयस्य वेङ्कटनारायणनामधेयस्य कनकगोत्रस्य वेङ्कटदेवी हनुमन्तरावनामधेयस्य विजयकुमारनामधेयस्य कनकगोत्रस्य प्रसादरावनामधेयस्य सत्यवतीनामधेयस्य जनगोत्रस्य नागेश्वरनामधेयस्य विजयलक्ष्मीनामधेयस्य सूर्यचन्द्रगोत्रस्य सत्यनारायणनामधेयस्य विजयलक्ष्मीनामधेयस्य देवान्द्रगोत्रस्य सुपालवनामधेयस्य कालीश्वरीनामधेयस्य कमलगोत्रस्य वेङ्कटेश्वरनामधेयस्य लक्ष्मीनामधेयस्य कमलगोत्रस्य मुरलीकृष्णनामधेयस्य नागलक्ष्मीनामधेयस्य यागितागोत्रस्य गोलक्ष्मीनामधेयस्य वेङ्कटनाथनामधेयस्य उल्लाटगोत्रस्य केशवनामधेयस्य मौलिकानामधेयस्य मूलकलगोत्रस्य श्रीनिवासरावनामधेयस्य रोजनीनामधेयस्य कमलगोत्रस्य कोटेश्वरनामधेयस्य कडिकुमारनामधेयस्य कुटुम्बारायणश्रीरोजमानस्य जलनिर्गोत्रस्य पारवनामधेयस्य रोजानामधेयस्य चन्द्रगोत्रस्य कृष्णनामधेयस्य पुण्यनामधेयस्य कुटुम्बारायणस्य नागेन्द्रनामधेयस्य गोपालनामधेयस्य जगन्नाथगोत्रस्य नामधेयस्य कृष्णकुमारनामधेयस्य मित्रगोत्रस्य देवेश्वरनामधेयस्य मल्लेश्वरीनामधेयस्य कमलगोत्रस्य श्रीनिवासरावनामधेयस्य पद्मावतीनामधेयस्य श्रीगणगोत्रस्य नागराजनामधेयस्य गङ्गानामधेयस्य कौशलगोत्रस्य रामयनामधेयस्य इन्द्रनामधेयस्य चित्रगोत्रस्य मधुसूदननामधेयस्य त्रिदेवीनामधेयस्य मित्रगोत्रस्य श्रीनिवासरावनामधेयस्य विजयलक्ष्मीनामधेयस्य वसन्तगोत्रस्य देवीनामधेयस्य राजविघ्नेशनामधेयस्य चन्द्रिकानामधेयस्य पशुगोत्रस्य साईभास्करनामधेयस्य श्रीजनामधेयस्य भावनगोत्रस्य रङ्गानामधेयस्य वेङ्कटरामनामधेयस्य वीरगोत्रस्य नन्दीनामधेयस्य रङ्गेतनामधेयस्य शनिगोत्रस्य हनुमन्तरावनामधेयस्य राजेश्वरीनामधेयस्य विनाथगोत्रस्य सीतारामनामधेयस्य वेङ्कटनामधेयस्य कचरगोत्रस्य दत्तानामधेयस्य सुष्मानामधेयस्य भारद्वाजगोत्रस्य सुब्बारावनामधेयस्य वेङ्कटलक्ष्मीपद्मावतीनामधेयस्य जनगोत्रस्य
माहेश्वरनामधेश्च पद्मावतीनामधेवत्य चन्द्रमानवतस्य शिवकृष्णनामधेश्च वैभवतस्य वेणुबाबुनामधेश्च रुणानामधेवत्य वैभवतस्य मुरलीकृष्णनामधेश्च कृष्णकुमारनामधेवत्य वैभवतस्य हरिचरणनामधेश्च वेङ्कटलक्ष्मीनामधेवत्य गोविन्दस्य श्रीनिवासनामधेश्च राणीनामधेवत्य भागवतस्य पद्मानामधेवत्य ज्योतिनामधेवत्य वेणुबाबुतस्य मद्रगीनामधेश्च शिक्षकनामधेवत्य कण्डभगवतस्य लक्ष्मीनामधेवत्य निरञ्जयनामधेश्च चन्द्रभागवतस्य रङ्गनामधेश्च कृष्णवेणुनामधेवत्य जलकण्डभगवतस्य रङ्गनामधेश्च माधवेनामधेवत्य पत्रावतस्य आदिनामधेश्च रुक्मानामधेवत्य पुष्पभगवतस्य श्रीनामधेश्च लक्ष्मी रमणनामधेवत्य काश्यभगवतस्य चन्द्रदेवनामधेश्च परिकुमारनामधेवत्य वेभागवतस्य कृष्णविजयनामधेश्च विनीतनामधेवत्य कोमलभगवतस्य गोपालनामधेश्च द्रौजनामधेवत्य भारद्वाजवतस्य बालकुलकृष्णनामधेश्च ललितानामधेवत्य वेभागवतस्य मणिबाबुनामधेश्च सत्यवतीनामधेवत्य पुरावतस्य आदिनारायणनामधेश्च राधारत्ननामधेवत्य कदेकवतस्य जगन्नाथनामधेश्च कृष्णवेणनामधेवत्य गोवर्णवतस्य सत्यनारायणनामधेश्च वेङ्गायमनामधेवत्य सहकुटुम्बानां श्रोयमानस्य पालकवतस्य सत्यारेणामधेश्च राधानामधेवत्य बैडवारस्य बाबुनामधेश्च विजयानामधेवत्य पर्वतस्य गोवर्णनामधेश्च धनलक्ष्मीनामधेवत्य मातान्द्रवतस्य करुणाकरनामधेश्च नागरनामधेवत्य विठ्ठलवतस्य कृष्णारेणामधेश्च इन्दुरामधेवत्य कन्दमदेवारवतस्य जगन्नाथनामधेश्च श्रीदेवीनामधेवत्य ग्रन्थधरवतस्य जोगुमारनामधेश्च लक्ष्मीकान्तनामधेवत्य गङ्गावतस्य कमलायनामधेश्च राणीनामधेवत्य परिवारवतस्य पुरन्दरजगन्नामधेश्च नमदानामधेवत्य परिवारवतस्य जगन्नाथनामधेश्च उमावरनामधेवत्य परिवारवतस्य वेङ्कटेश्वरनामधेश्च यदावतीनामधेवत्य जगन्नाथस्य दामोदरनामधेश्च त्रिवेणीनामधेवत्य जनकारवतस्य रामकृष्णनामधेश्च रमादेवनामधेवत्य कश्यपवतस्य रामभावनामधेश्च शान्तकुमारनामधेवत्य कश्यपवतस्य सत्यनारायणनामधेश्च महालक्ष्मीनामधेवत्य नरेन्द्रवतस्य नन्दनामधेश्च रत्नकुमारनामधेवत्य नागुडम्बाला अष्टभोजमानदोजमानस्य आत्मेश्वरतस्य निदानामराजनामधेश्च राजीवनामधेवत्य सनातनब्रह्मज्योतस्य दुर्गावतारनामधेश्च राजेश्वरीनामधेवत्य रुद्राक्षवतस्य नागराजनामधेश्च अलैक्यनामधेवत्य जगन्नाथस्य हनुमन्तनामधेश्च लक्ष्मीनामधेवत्य पूर्णवतस्य कृष्णमूर्तिनामधेश्च दुर्गानामधेवत्य कमलवतस्य तिरुपतिनामधेश्च लक्ष्मीनामधेवत्य जगन्नाथस्य अञ्जयनामधेश्च रजनीनामधेवत्य विष्णुवतस्य रामगोपालनामधेश्च नागमण्डलभुजमस्रावनामधेवत्य वीरनामधेश्च नागविश्वनाथनामधेश्च रमादेवनामधेवत्य मार्कण्डेयवतस्य अमलयनामधेश्च सुपलक्ष्मीनामधेवत्य सिद्धेशनामधेश्च लक्ष्मीश्वरीशनामधेवत्य नागुडम्बाला मणिभद्रब्रह्मज्योतस्य चोगाजलनामधेश्च लक्ष्मी भवानामधेवत्य कमलवतस्य श्रीरामनामधेश्च वेङ्कटमनामधेवत्य चन्द्रवतस्य मल्लयनामधेश्च कृष्णकुमारनामधेवत्य भगतन्द्रभट्टवतस्य श्रीनिवासरावनामधेश्च लक्ष्मीनामधेवत्य विवाहवतस्य सत्यनारायणनामधेश्च सत्यवतीनामधेवत्य पूर्णवतस्य उमामहेश्वरनामधेश्च प्रमेयनारायणनामधेवत्य वतुलवतस्य वेङ्कटनारायणनामधेश्च वेङ्कटमनामधेवत्य परिवारवतस्य राजगोपालनामधेश्च ज्योतिनामधेवत्य परिवारवतस्य वेङ्कटेश्वरनामधेश्च लक्ष्मीनामधेवत्य जगन्नाथस्य रघुकुमारनामधेश्च राधानामधेवत्य गोवर्णवतस्य कुटुम्बनामधेश्च कुमारवतस्य कुटुम्बनामधेश्च स्वाधीनामधेवत्य जलावतस्य अजयकुमारनामधेश्च रजनीनामधेवत्य पौर्णमाश्चरोजमाश्च गन्धारवतस्य रघुकुमारनामधेश्च ज्योतिनामधेवत्य प्रभावतस्य यालान्ध्रनामधेश्च उषानामधेवत्य पौर्णिमहार्जवतस्य वर्णनामधेश्च उषानामधेवत्य ग्रन्थधरवतस्य हरिप्रदासनामधेश्च जयकुमारनामधेवत्य परिवारवतस्य वेणुभास्करनामधेश्च राधनामधेवत्य लग्नवतस्य सत्यनारायणनामधेश्च चन्द्रनामधेवत्य वैवारवतस्य वेङ्कटनामधेश्च शतमनामधेवत्य वशिष्ठवतस्य रोजनामधेवत्य जनिकानामधेवत्य जयमङ्गलविजयरामराजनामधेश्च कनपौरवतस्य रामप्रदासनामधेश्च राजलक्ष्मणामधेवत्य रावणपानां पौरकण्डवतस्य मुक्कण्डयनामधेश्च कृष्णकुमारनामधेवत्य जगन्नाथवतस्य चैतन्यप्रमाजनामधेश्च राजलक्ष्मणामधेवत्य पुट्टालवतस्य सत्यनारायणनामधेश्च सरस्वतीनामधेवत्य भद्रवतस्य चन्द्रशेखरनामधेश्च वरलक्ष्मणामधेवत्य पौर्णवतस्य भास्करनामधेश्च सुरोजनामधेवत्य देवदेवतस्य नागवरप्रसादनामधेश्च उषानामधेवत्य दुर्गवतस्य श्रीनिवासनामधेश्च नागलक्ष्मीनामधेवत्य अपनतवतस्य रामबाबुनामधेश्च कल्याणीनामधेवत्य नरेन्द्रवतस्य प्रतापनामधेश्च लक्ष्मीकान्तनामधेवत्य सचिवादिमानवतस्य मोहनरावनामधेश्च पार्वतीनामधेवत्य रावणपानां भूतवतस्य रामकृष्णारेड्डिनामधेश्च सुपलक्ष्मीनामधेवत्य पुण्यवतस्य रामकृष्णारेड्डिनामधेश्च विजयारेड्डिनामधेश्च मधुरावतस्य रामचन्द्रनामधेवत्य कमलवतस्य पुलारावनामधेश्च नागेन्द्रनामधेवत्य कमलवतस्य वेङ्कटेश्वरनामधेश्च कृष्णकुमारनामधेवत्य योगनामधेश्च कृष्णारेड्डिनामधेश्च कमलमनामधेवत्य मधुरवतस्य वण्डारेड्डिनामधेश्च वेङ्कटरामनामधेवत्य पुट्टालवतस्य कृष्णारेड्डिनामधेश्च इन्द्रनामधेवत्य मधुरवतस्य साम्बदवरामनामधेश्च रमादेवीनामधेवत्य मधुरवतस्य नागेन्द्रनामधेश्च वेङ्कटरामनामधेवत्य मुच्चलवतस्य माधवरामनामधेश्च
चंद्रकलानामधेवत्या नवलवत्रस्य नागरिणामधेवत्य कृष्णवेरणामधेवत्य मधुराणवत्रस्य पोलारिणामधेवत्य पद्मानामधेवत्य रगरेवत्रस्य कृष्णारणामधेवत्य तिरुपतमनामधेवत्य वचस्वात्रस्य वेङ्कटसदेवमानामधेवत्य वाणीनामधेवत्य कलिंगवत्रस्य भारतनामधेवत्य सत्यनारायणामधेवत्य मंगलवत्रस्य लक्ष्मणामधेवत्य पद्मानामधेवत्य विनोदवत्रस्य वेङ्कटनामधेवत्य पद्मनामधेवत्य कमलवत्रस्य रामकृष्णनामधेवत्य नागरिणामधेवत्य चन्द्रवत्रस्य राजदेवनामधेवत्य स्वाधीनमधेवत्य मधुरवत्रस्य अनन्तमस्सानामधेवत्य वरलक्ष्मीनामधेवत्य मंगलवत्रस्य नागरिणामधेवत्य सुनीतनामधेवत्य पद्मनामधेवत्य जबलारिणामधेवत्य लक्ष्मीकृष्णवेरणामधेवत्य मधुराणवत्रस्य नारायणगणनामधेवत्य भवनवत्रस्य शिवशङ्करनामधेवत्य श्रीकान्तनामधेवत्य भगवानवत्रस्य रघुरामनामधेवत्य रावण्यनामधेवत्य विरजवत्रस्य अजयकुमारनामधेवत्य सौजन्यनामधेवत्य विरजवत्रस्य सतीनामधेवत्य श्रीदेवीनामधेवत्य कविदारवत्रस्य विनयनामधेवत्य प्रियाङ्गनामधेवत्य दिलजवत्रस्य मधुष्टामनामधेवत्य लीलासुन्दरामधेवत्य विवर्धनवत्रस्य वेङ्कटसुब्बानामधेवत्य लक्ष्मीनामधेवत्य विजयपरवत्रस्य वीरावणनामधेवत्य रामनामधेवत्य पुरोगमधस्य जयवासनामधस्य इन्द्राज्योतिरामधस्य गवनमधस्य कृष्णैनामधस्य सावज्ञनामधस्य माधवन्दरवत्रस्य वेणुगोपालकृष्णनामधस्य नागमनामधस्य कनपवत्रस्य धनवादरामधस्य भास्कररामधस्य कृष्णलक्ष्मीनामधस्य विदुरवत्रस्य अनन्तरामनामधस्य धनलक्ष्मीनामधस्य विडुवालत्रस्य वेङ्कटेश्वरामनामधस्य जन्मनामधस्य विडुवालत्रस्य राधाकृष्णनामधस्य नागमनामधस्य परिमलवत्रस्य राजानामधस्य रमादेवनामधस्य जन्मभद्रनलवत्रस्य रविजोनामधस्य लक्ष्मीनामधस्य तलेन्द्रवत्रस्य माधवरटनामधस्य वेङ्कटरमणामधस्य परिमलवत्रस्य वायुवानस्य विष्णुवत्रस्य श्रीनिवासनामधस्य वेङ्कटरामनामधस्य दिनवत्रस्य रामनामधस्य रत्नामधस्य शिववत्रस्य मल्लिकार्जुननामधस्य लक्ष्मीनामधस्य दीक्षितानामधस्य परिमलवत्रस्य विश्वनामधस्य भोराजनामधस्य दावडम्बार हरिवत्रस्य नवरामप्रधानामधस्य भवानीनामधस्य जम्बारामधस्य भोमचन्द्रनामधस्य नागरक्षनामधस्य पल्लवत्रस्य पल्लवत्रस्य काशीनामधस्य सिद्धनामधस्य मोदवत्रस्य श्रीनिवासनामधस्य रमादेवनामधस्य जयकुमारवत्रस्य रमणैनामधस्य हरिलक्ष्मीनामधस्य डुलवत्रस्य हनिनामधस्य वेङ्कटरामनामधस्य अम्बलवत्रस्य वेङ्कटनामधस्य कोटेश्वरनामधस्य मत्वरवत्रस्य भूषणनामधस्य रमादेवनामधस्य सूर्यचन्द्रवत्रस्य ब्रह्महेनामधस्य कृष्णकुमारनामधस्य प्रद्रस्य ब्रह्मवत्रस्य कृष्णमोहनामधस्य वेङ्कटविजयलक्ष्मीनामधस्य वेदेन्द्रवत्रस्य श्रीनिवासनामधस्य रमादेवनामधस्य जयवत्रस्य राजेन्द्रनामधस्य नमदानामधस्य पुत्रवत्रस्य रामरेड्डिनामधस्य नमोनामधस्य नगरवत्रस्य वेङ्कटकृष्णारेड्डिनामधस्य लक्ष्मीनाथनामधस्य पौचवरवत्रस्य नागेन्द्रनामधस्य नागराजनामधस्य वालेन्द्रवत्रस्य नागराजनामधस्य नागेन्द्रनामधस्य धनवत्रस्य ब्रह्मवत्रस्य वेङ्कटनामधस्य विजयलक्ष्मीनामधस्य रघुवत्रस्य रामकृष्णारेड्डिनामधस्य शिल्पायजनामधस्य चन्द्रवत्रस्य प्रेरणामधस्य श्रद्धास्वदानामधस्य छत्रवत्रस्य वेङ्कटरामहेश्वरनामधस्य लक्ष्मीनारायणनामधस्य अष्टरोजमानस्य देवदत्तवत्रस्य श्रीनिवासनामधस्य कृष्णकुमारनामधस्य चण्डवत्रस्य वेङ्कटरेड्डिनामधस्य विजयलक्ष्मीनामधस्य हरिवरवत्रस्य जयवररेड्डिनामधस्य कृष्णप्रियनामधस्य नानलवत्रस्य श्रीनिवासरेड्डिनामधस्य राधानामधस्य पुण्यवत्रस्य वेङ्कटरेड्डिनामधस्य लावण्यनामधस्य जनकरेणुवत्रस्य वेङ्कटेश्वरनामधस्य शतमनामधस्य कमलवत्रस्य वेङ्कटनारायणनामधस्य लक्ष्मणामधस्य नागवरवत्रस्य रामकृष्णामधस्य विधाननामधस्य पुण्यवत्रस्य नागमल्लेश्वरनामधस्य नागवरनामधस्य परिमलवत्रस्य श्रीनिवासनामधस्य कृष्णकुमारनामधस्य रघुवत्रस्य श्रीकान्तनामधस्य कुमारनामधस्य रघुवत्रस्य जपारनामधस्य पद्मानामधस्य तिरुमलवत्रस्य मङ्गलनामधस्य कुमारनामधस्य श्रीधरवत्रस्य वचनामधस्य लक्ष्मणामधस्य देवचन्द्रवत्रस्य कृष्णारामनामधस्य धनश्रीनामधस्य चन्द्रमवत्रस्य वेङ्कटसत्यनारायणनामधस्य कृष्णवेरणामधस्य अवलोकवत्रस्य वेङ्कटकृष्णारामनामधस्य विपरीतवत्रस्य वेङ्कटेश्वरनामधस्य श्रीदेवीनामधस्य नवरम्बार सुन्दरस्तवत्रस्य वेङ्कटदुर्गविजयकुमारनामधस्य नागरत्नामधस्य कडिमलवत्रस्य नागेश्वरनामधस्य नागमनामधस्य श्रीधरवत्रस्य अजितेयरामनामधस्य वेङ्कटदुर्भवनामधस्य कर्णवत्रस्य रमेशनामधस्य कल्याणीनामधस्य कविदरवत्रस्य राधाकृष्णमूर्तनामधस्य सत्यवतनामधस्य मिथुनगरवत्रस्य नारायणनामधस्य कस्तूरीनामधस्य जनपालवत्रस्य अरुणानामधस्य अभिनयरेड्डिनामधस्य रामरत्ननामधस्य मिथुनगरवत्रस्य वेङ्कटनारायणनामधस्य श्रीदेवीनामधस्य जनकवत्रस्य नरेन्द्रनामधस्य नामधस्य परमलवत्रस्य वेङ्कटेश्वरनामधस्य मणिकुमारनामधस्य श्रीचन्द्रवत्रस्य वीरनामधस्य जगन्नामधस्य गुणकुलवत्रस्य वेङ्कटेश्वरनामधस्य वेङ्कटरामनामधस्य परिमलवत्रस्य रामकृष्णनामधस्य राजेश्वरीनामधस्य सानकुलवत्रस्य हे भरतनामधस्य निकितानामधस्य हरिकुलवत्रस्य वेङ्कटरामकृष्णनामधस्य लक्ष्मणामधस्य परिवालवत्रस्य उदयकृष्णनामधस्य ज्योतिनामधस्य हिरवालवत्रस्य श्रीनिवासनामधस्य भवानीनामधस्य नूरवत्रस्य श्रीनिवासरामनामधस्य
श्रीदेवी नामधेवत्या मेडिपालवत्रस्य विक्रमावधेवत्या चुवाजिनामधेस्य सरितानामधेवत्या अश्वयमानोजमानस्य भागवतस्य रामकृष्णनामधेस्य सुजातनामधेवत्या कुमारवत्रस्य रामकृष्णनामधेस्य स्वाधीनामधेवत्या भागवतस्य राधाकृष्णनामधेस्य श्रीलिंगामधेवत्या गायधर्वतस्य रामारावनामधेस्य रामतुलसनामधेवत्या लोकपत्रोद्भवस्य श्रीकान्तनामधेस्य सुमदेनामधेवत्या जम्बालवत्रोद्भवस्य सुजनकान्तेकनामधेस्य दुर्गाभारनामधेवत्या मृगनलवधस्य नागेश्वरनामधेस्य उषारानामधेवत्या साकुटुम्बानां क्षेमस्थैर्यैर्विजयाभायोरोग्यैश्वर्यावै मनोवञ्जाश्च गम्याद्धवलदित्यद्धम्मजासक्ते एकादश रुद्रवाराभिषेकाञ्च करिष्ये